देवी नारायणीयं दशकं 38। अन्तर्मुखो स्वशुभेच्छयैव स्वयं विमर्शेन मनोमलानि दृष्ट्वा शमाद्यैर्धुनिते समूलं सभाग्यवान् देवि तव प्रियश्च न वेदशास्त्राध्ययनेन तीर्थसंसेवया दानतपोव्रतैर्वा शुद्धिं मनो याति तव स्मृतेस्तद् वैषद्यमादर्शवदेति मातः शुद्धिर्न यज्ञेन यजञ्च शाङ्कः पत्नीं गुरो प्राप भृशं स्मरार्थः शतक्रतुर्गौतमधर्मपत्नीम् अगाधकल्यां मदनेषु विद्धः सविघ्नकारी तपसां मुनीनां गतस्पृहं योगिवरं प्रशान्तं हा विश्वरूपं पविना जगान न किञ्चनाकार्यमधर्मबुद्धेः मुनिर्वसिष्ठः खलु तीर्थसेवी तपोनिधिर्गादिसुतश्च कोपात् उभौ मितश्येपतुराढिभावं प्राप्तः किलैको भगतां परश्च धनानि पृष्ठानि गुरून् अदातृन् स्वान् भार्गवान् पुत्रकळत्रभाजः क्रुद्धा परं हैहगभूमिपालानि अपीडयन् कोऽत्र विशुद्धचित्तः कुर्यान्न किं लोभहतो मनुष्यो युधिष्ठिराद्या अपि धर्मनिष्ठाः पितामहं बन्धुजनान् गुरुंश्च रणे निजग्नो खलु राज्यलोभात् कृष्णोपदिष्टो जनमेजयस्तु शुद्धान्तरङ्गपितरं मखेन परीक्षितं पापविमुक्तमार्यं विधायते प्रापयति स्म लोकं सदा सदाचाररतो विविक्ते देशे निषण्णश्चरणाम्बुजे ते ध्यायन् अजस्रं निजवासनायो निर्माष्टिसत्त्वन्मयतामुपैति ज्ञानं न भक्तिर्न तपो न योगबुद्धिर्न मे चित्तजयोऽपि मातः अन्धं तमोहं प्रविशामि मृत्योः समुद्धरेमं वरदे नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते। जय आदिपराशक्ति की जय। नारायणीयं दशकं 39। सुधा समुद्रो जगतां त्रयाणां छत्री भवन्मञ्जुतरङ्गफेनः सवालुकाशङ्कविचित्ररत्नः सतारकव्योमसमो विभाति तन्मध्यदेशे विमलं मणिद्वीपाख्यं पदं देवी विराजते ते यद्युच्यते संस्मृतिनाशकारी सर्वोत्तरं पावनपावनं च तत्रास्तयो धातुमयो मनोज्ञः सालो महासारमयस्ततश्च एवं च ताम्रादिमया किल अष्टादशातिचित्रा वर्णालसन्ति तैरावृतं ते पदमद्वितीयं विभाति चिन्तामणिसद्मदेवी सन्त्यत्र सस्तम्भसहस्ररम्य शृङ्गारमुक्त्यादि कमण्डपाश्च ब्रह्माण्डकोटिसुखमावसन्तः उपासकास्ते मनुजासुराश्च दैत्याश्च सिद्धाश्च तथेतरे च यदन्ततो यान्ति पदं तदेतत् त्वं मण्डपस्था बहुशक्तियुक्ता शृणोषि देवी कलगीतकानि ज्ञानं विमुक्तिं च ददासि लोकरक्षामजस्रं कुरुषे च देवी मञ्चोऽस्ति चिन्तामणिगेहतस्ते ब्रह्मा हरि रुद्र इहेश्वरश्च पुरा भवन्तस्य सदाशिवस्तु विराजते सत्फलकत्वमाप्तः
तस्योपरि श्रीभुवनेश्वरी त्वं सर्वेश वामाङ्गतले निषण्णा चतुर्भुजा भूषणभूषिताङ्गी निर्व्याजकारुण्यवती विभासी प्रतिक्षणं कारयसि त्वमिच्छ ज्ञानक्रियाशक्तिसमन्वितात्र त्रिमूर्तिभिः शक्तिसहस्रयुक्त ब्रह्माण्डसर्गस्थितिसंहृतिश्च सा त्वं हि वाचां मनसोऽप्यगम्य विचित्ररूपासि सदाप्यरूप पुरः सतां सन्निहिता कृपार्द्र सदा मणिद्वीपनिवासिनी च मातर्मदन्तःकरणे निषण्णा विद्यामयं मां कुरु बन्धमुक्तं बन्धं च मोक्षं च ददास्य सक्त दासोऽस्मि ते देवि नमो नमस्ते सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीवो उपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 40। आद्येति विद्येति च कथ्यते याचोदयद्बुद्धिमुपासकस्य ध्यायामि तामेव सदापि सर्वचैतन्यरूपां भवमोचनीं त्वां प्रतिष्ठतान्तःकरणेस्तु वाङ्मे वदामि सत्यं न वदामि असत्यं सत्योक्तिरेनं परिपातु मां मे श्रुतं च मा विस्मृतिमेतु मातः तेजस्वि मेदितमजस्रमस्तु मा परद्वेषमतिश्च देवी करोमि वीर्याणि समं सुहृद्भिः विद्या परा सावतु मां प्रमादात् त्वं रक्ष मे प्राणशरीरकर्म ज्ञानेन्द्रियान्तःकरणानि देवी भवन्तु धर्मा मयि वैदिकास्ते निराकृतिर्मास्तु मितकृपार्द्रे यत् श्रूयते यत् खलु दृश्यते च तदस्तु भद्रं सकलं यजत्रे त्वां संस्तुवन् अस्तसमस्तरोग आयुष्शिवे देवहितं नयानि अविघ्नमायात्विक विश्वतो मे ज्ञानं प्रसन्ना मम बुद्धिरस्तु नावेव सिन्धुं दुरितं समस्तं त्वत्सेवयैवातितरामि देवी उर्वारुकं बन्धनतो यतैव तथैव मुच्चेय च कर्मपाशात् त्वां त्र्यम्बकां कीर्तिमतीं यजेय सन्मार्गतो मां नय विश्वमातः क्षीणायुषो मृत्युगतान् सुशक्त्या दीर्घायुषो वीतभयान् करोषि सङ्गच्छतः संवदतश्च सर्वान् परोपकारैकरतान् कुरुष्वै मर्त्योऽयहं बालिशबुद्धिरेव धर्मानभिघ्नोऽपि अपराधकृच्च हा दुर्लभं मे कपि हस्तपुष्पसुमाल्यवच्छीर्णमिदं नृजन्म यथा पतावारि यथा च घौस्वं वत्सं तथा धावतु मां मनस्ते विश्वानि पापानि विनाश्य मे यद् भद्रं शिवे देहि तदार्तिहन्त्री बहुक्तिभिः किं विदितस्त्वयाहं पुत्रशिशुस्तेन च वेद्मि किञ्चित् आगच्छ पश्यानि मुखारविन्दं पदाम्बुजाभ्यां सततं नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय। नारायणीयं दशकं 41।
देवी त्वदवास्यमिदं न किञ्चित् वस्तु त्वदन्यत् बहुदेव भासि देवासुरासृक्पनराधिरूप विश्वात्मिके ते सततं नमोऽस्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते न जन्मते कर्म च देवि लोकक्षेमाय जन्मानि ददासि मातः करोषि कर्माणि च निःस्पृहा त्वं जगद्विधात्रे सततं नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते तत्त्वत्पदं यद्ध्रुवमारुरुक्षुः पुमान् व्रते निश्चलदेहचित्तः करोति तीव्राणि तपांसि योगी तस्यै नमस्ते जगदम्बिकायै सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते त्वदाज्ञया वात्यनिलोनलश्च ज्वलत्युदेति द्रुमणिष्यसि च निजैर्निजैः कर्मभिरेव सर्वे त्वां पूजयन्ते वरदे नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते भक्तिर्नवल्या यत एव देवी रागाधिरोगाभिभवादिमुक्ताः मर्त्यादयस्त्वत्पदमाप्नुवन्ति तस्यै नमस्ते भुवनेशि मातः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते सर्वात्मना यो भजते त्वदङ्घ्रिं माया तवामुष्य सुखं ददाति दुःखं च सा त्वद्विमुखस्य देवी मायाधिनादे सततं नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते दुःखं न सुखं सुखं च त्वद्विस्मृतिर्दुःखमसह्यभारं सुखं सदा त्वत्स्मरणं महेशि लोकायशं देहि नमो नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते पतन्तु ते देवि कृपाकटाक्षाः सर्वत्र भद्राणि भवन्तु नित्यं सर्वोऽपि मृत्योऽमृतत्वमेतु नश्यन्तु अभद्राणि शिवे नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते नमो नमस्ते अखिलशक्तियुक्ते नमो नमस्ते जगतां विधात्रे नमो नमस्ते करुणार्द्रचित्ते नमो नमस्ते सकलार्तिहन्त्रे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते दुर्गे महालक्ष्मी नमो नमस्ते भद्रे मघावाणी नमो नमस्ते कल्याणी मातङ्गी रमे भवानी सर्वस्वरूपे सततं नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते यत्किञ्चिदज्ञातवदेकदेवी नारायणीयं रचितं मयेदम् अभद्रनाशाय सतामिताय तव प्रसादाय च नित्यमस्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते सच्चिदानन्दरूपान्ता गायत्री प्रतिपादिता नमामि ह्रीमहीं देवीं धियो यो न प्रचोदयात् जय आदिपराशक्ति की जय।